नमस्कार मित्राणि शुभसन्ध्या। अद्य वयं 2016 तमवर्षस्य संस्कृतप्रश्नपत्रस्य अभ्यासं पुनश्च विश्लेषणं कुर्मः। अस्मिन् पर्याये वयं केवलं शिक्षादानपद्धतिविषये ये प्रश्नाः तस्मिन् वर्षे आसन् तेषां प्रश्नानाम् एव अभ्यासं कुर्मः। अन्यं यत् व्याकरणसम्बन्धीयप्रश्नाः सन्ति तेषां विषये वयम् अन्यस्मिन् पर्याये आलोचनां कुर्मः। यतोहि व्याकरणसम्बन्धीयप्रश्नाः बहु सरलाः भवन्ति, तत्र तथा कठिनतां न भवति, किन्तु शिक्षादानपद्धत्यां ये प्रश्नाः आगच्छन्ति तत्र कदाचित् काठिन्यताम् अनुभवन्ति छात्राः। अतः अस्मिन् पर्याये अस्माकं चर्चाविषयः केवलं शिक्षादानपद्धतिसम्बन्धीयप्रश्नानाम् एव अस्ति। इतः पूर्वं वयं शिक्षादानपद्धतिविषये शिक्षणस्य उद्देश्यं, शिक्षण भाषासाहित्यशिक्षणस्य पद्धतीनां विषये अपि अध्ययनं कृतवन्तः। यदि भवन्तः एतेषु विषयेषु पूर्वं न अध्ययनं कृतवन्तः तर्हि उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः अध्ययनं कर्तुम् अर्हन्ति। तर्हि इदानीं प्रारम्भं वयं कुर्मः। प्रथमः प्रश्नः अस्ति, आविष्कारपद्धतिः इत्युक्ते का? अर्थात् आविष्कारपद्धतिः का पद्धतिः इति प्रश्नः अस्ति। प्रथमः प्रश्नः। अत्र चत्वारः विकल्पाः सन्ति। आरोहपद्धतिः, प्रत्यक्षपद्धतिः, अवरोहपद्धतिः, परोक्षपद्धतिः इति चत्वारः पद्धतयः सन्ति। ये उत्तरं जानन्ति ते कामेण्ट् बाक्स् मध्ये अपि उत्तरं लेखितुम् अर्हन्ति। पूर्वमपि अहं पाठितवान्, तत्र उक्तवान् आरोहपद्धतिः इत्युक्ते का, प्रत्यक्षपद्धतिः इत्युक्ते का, अवरोहपद्धतिः इत्युक्ते का, परोक्षपद्धतिः इत्युक्ते का। अत्र यद् सम्यक् उत्तरं भवति, आविष्कारपद्धतिः इत्युक्ते भवति आरोहपद्धतिः। अत्र सम्यक् उत्तरम् अस्ति, आरोहपद्धतिः एव आविष्कारपद्धतिः नाम्ना प्रसिद्धा अस्ति। कदाचित् प्रश्नः अपि आगन्तुं शक्नोति ऐषमः अपि, आरोहपद्धत्याः अपरं नाम किम्? एवमपि कदाचित् प्रश्नः आगन्तुं शक्नोति। यथा अहं विश्लेषणं कृतवान् 2016, 18, 19 वर्षत्रयस्य प्रश्नपत्रस्य अपि अहं विश्लेषणं यदा कृतवान् तत्र अहं दृष्टवान् प्रायः प्रश्नाः समानाः एव भवन्ति। अतः कदाचित् अपि एषः प्रश्नः तत्र भवितुम् अर्हति, आरोहपद्धत्याः अपरं नाम किं? तत्र उत्तरम् आविष्कारपद्धतिः भवति। अस्तु, इदानीं द्वितीयं प्रश्नं वयं पश्यामः। आरोहपद्धतेः गुणरूपेण स्वीक्रियते। पूर्वमहम् आरोहपद्धतिविषये किञ्चित् वदामि। आरोहपद्धतिः इत्युक्ते किम्? आरोहपद्धतिद्वारा वयं व्याकरणं पाठयामः। अन्वयपद्धतिः वा परोक्षपद्धतिद्वारा पद्यं भवति, किन्तु आरोह अवरोह पद्धतिद्वारा वयं व्याकरणं पाठयामः। आरोहपद्धतिमध्ये किम् अस्ति? प्रारम्भिकसमये तत्र उदाहरणं भवति, अनन्तरं निरीक्षणं भवति, पुनः नियमः सः तत्र वदति, अनन्तरं परीक्षणं करोति। एतदस्ति आरोहपद्धतिः। एतस्याः पद्धत्याः आविष्कारः जोस् फल्डेन् महोदय अकरोत्। तत्र गुणः अपि बहवः सन्ति। गुणः अर्थात् उत्तमः गुणः कः आसीत्? अत्र चत्वारः विकल्पाः सन्ति। शिक्षादानं सुविधाजनकं भवति, प्रत्येकपद्धतिद्वारा शिक्षादानं सुविधां भवति, शिक्षाग्रहणम् आनन्ददायकं भवति, पाठ्यसमापनं न समयसापेक्षं, मेधाविनः छात्राः विशेषतः आहरणं कुर्वन्ति। आरोहपद्धतिद्वारा कदाचित् परीक्षासु अपि प्रश्नः एवं भवितुम् अर्हति, आरोहपद्धतिद्वारा किं पाठनं भवति? तत्र उत्तरं भवति व्याकरणपाठनं। पुनश्च आरोहपद्धत्याः आविष्कारः कः कृतवान्? एवमपि कदाचित् प्रश्नः भवितुम् अर्हति। अत्र सम्यक् उत्तरं भवति शिक्षाग्रहणम् आनन्ददायकं भवति। अत्र उत्तरं द्वितीयविकल्पः भवति, शिक्षादानं किं भवति? अत्यन्तम् आनन्ददायकं भवति। यदा वयम् आरोहपद्धतिद्वारा शिक्षाग्रहणं कुर्मः तदा अस्माकं शिक्षा अत्यन्तम् आनन्ददायकं भवति। तृतीयः प्रश्नः, प्रत्यक्षपद्धतेः कति सोपानानि सन्ति? प्रत्यक्षपद्धतिः अर्थात् डैरेक्ट् मेथड्। जानन्ति भवन्तः सर्वे अपि, प्रत्यक्ष अर्थात् डैरेक्ट् मेथड्। अस्माकं यूट्यूब् कक्षा अपि प्रत्यक्षपद्धत्याः उदाहरणम् अस्ति। प्रत्यक्षपद्धत्याः पाठनाय अपि सर्वे सर्वत्र अपि वदन्ति। एषा पद्धतिः प्रारम्भिकसमये फ्रान्स् देशे आङ्ग्लभाषापाठनकाले एव प्रारम्भः अभवत्।
इदानीं पश्यामः प्रत्यक्षपद्धतेः कति सोपानानि सन्ति। अत्र विकल्परूपेण 4 सन्ति, 5, 7, 8, 8। ये सम्यक् उत्तरं जानन्ति ते कामेण्ट् बाक्स् मध्ये अपि उत्तरं लेखितुम् अर्हन्ति। प्रत्यक्षपद्धते 5 सोपानानि सन्ति। अस्माकं यत् प्रत्यक्षपद्धतिः अस्ति, प्रत्यक्षपद्धत्यां 5 सोपानानि सन्ति। तया पद्धत्या एव भाषा पाठनीयम् इति सर्वे सर्वत्र वदन्ति। उदाहरणं यथा संस्कृतभारत्याः सम्भाषणशिबिरं भवति, तत्र ते प्रत्यक्षपद्धतिद्वारा एव पाठयन्ति। सरलम् उदाहरणं स्थापयन्ति, दृश्यश्रव्य उपकरणानाम् अपि प्रयोगं कुर्वन्ति। शिक्षकः, अपरं प्रश्नमस्ति, शिक्षकः प्रश्नान् कृत्वा कस्मिन् सोपाने शिक्षादानकार्यं समापयति? किमस्ति अत्र? शिक्षकः प्रश्नान् कृत्वा कस्मिन् सोपाने शिक्षादानकार्यं समापयति? विकल्पाः सन्ति तुलनायां, प्रयोगे, उपस्थापनायाम्, आत्मीकरणे। प्रत्येकस्य विकल्पस्य अत्र वयम् अर्थं प्रारम्भिकसमये अवगच्छामः। तुलनायाम् अर्थात् यत्र तुलनां करोति। द्वितीयमस्ति प्रयोगे, प्रयोग अर्थात् वाक्यप्रयोगनिमित्तं यत्र वदति। उपस्थापनायाम् अर्थात् प्रारम्भिकसमये भवति उपस्थापना। आत्मीकरणे अर्थात् स्वव्यवहारे। अत्र समुचित उत्तरं भवति प्रयोगे। शिक्षकः किं करोति? यदा वाक्यं वदति अथवा शब्दं वदति तस्य प्रयोगं कर्तुं छात्रान् वदति। यदा छात्रः तस्य प्रयोगं जानाति तदनन्तरं सः तस्य शिक्षादानकार्यं तत्र समापयति। अत्र सम्यक् उत्तरं भवति प्रयोगे इति। अग्रे पश्यामः 5मः प्रश्नः, कः प्रत्यक्षपद्धत्याः दोषरूपेण स्वीक्रियते? अत्र वयं द्रष्टुम् अर्हामः प्रत्यक्षपद्धतितः इदानीं प्रश्नत्रयं प्रायः भवति। सरलात् कठिनं यावत् शिक्षादानं, मेधाविछात्राणां कृते न उपयुक्ता, विद्यार्थिनां यथा उचितं व्याकरणज्ञानं न भवति, सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। यदि भवत्सु कश्चन यदि संस्कृतभारत्याः सम्भाषणशिबिरे अन्यथा कुत्रचित् प्रत्यक्षपद्धत्या यदि पाठनम् अभवत् तर्हि सः जानाति अत्र कः दोषः अस्ति इति। अत्र समुचित उत्तरं भवति सीमितसमयमध्ये पाठ्यक्रमः समाप्तः न भवति। यथा अस्माकं कक्षा अस्ति, सरलसंस्कृतेन बोधयामि, अतः बहु समयः गच्छति, अतः सीमितसमयमध्ये किं भवति? पाठ्यक्रमः समाप्तः न भवति। अग्रे अस्ति डेस् व्याकरणस्मृतं। बहु सरलं प्रश्नः अस्ति। इतोपि सरलप्रश्नः अहं न जानामि। बहु सरलं प्रश्नं, घ्राणं, मुखं, श्रोत्रं, चक्षुः, एतादृशप्रश्नः अपि प्रायः मम स्मरणे न आगच्छति। 2019 अथवा 2018 मध्ये अपि एकं प्रश्नम् आसीत्, वेदाङ्गपुरुषस्य मुखं किम् इति। प्रश्नः समानः एव आसीत्, अर्थं समानः। वेदाङ्गपुरुषस्य मुखं किम्? अत्र वेदाङ्गपुरुषस्य मुखं भवति व्याकरणम्, अत्रापि उत्तरं भवति मुखम् इति। तथैव प्रश्नः वारं वारं किं भवति? आगच्छन्ति एव, समानप्रश्नः एव आगच्छति। व्यावहारिकव्याकरणं किम् उच्यते? अपरं प्रश्नमस्ति, व्यावहारिकव्याकरणं किम् उच्यते? व्यावहारिकव्याकरणं छन्दव्याकरणम् उच्यते। अग्रे अस्ति डॉक्टर भण्डारकर मतेन अनुवादपद्धति मुख्यतः कतिविधा? भण्डारकरं भवन्तः सर्वे जानन्ति इति अहं चिन्तयामि। अनुवादपद्धतिं यः भारते प्रारम्भं कृतवान् सः एव डॉक्टर भण्डारकरः इति। तस्य पूर्णनाम आसीत् डॉक्टर गोपालकृष्ण भण्डारकरः। अतः प्रायः भण्डारकरपद्धति 1954 तमे वर्षे प्रायः आरम्भः भवति इति अहं चिन्तयामि, मम स्मरणे अपि नास्ति। अत्र प्रश्नः अस्ति, डॉक्टर भण्डारकर मतेन अनुवादपद्धति मुख्यतः कतिविधा? अत्र ऑप्शन मध्ये अस्ति द्विविधा, त्रिविधा च षड्विधा। ये केपि सम्यक् उत्तरं जानन्ति ते तत्र कमेण्ट् बाक्स् मध्ये अपि प्रश्नक्रमाङ्कं लिखित्वा उत्तरमपि तत्र लिखितुम् अर्हन्ति। भण्डारकर किं कृतवान्? तत्र व्याकरण अनुवादपद्धत्याः आरम्भम् अत्र भारतवर्षे अकरोत्। तस्य पूर्णनाम अपि कदाचित् परीक्षासु अपि आगमिष्यति। भण्डारकरस्य पूर्णं नाम किम् आसीत्? डॉक्टर गोपालकृष्ण भण्डारकर इति।
हा अत्र विकल्पाः सन्ति द्विविध त्रिविध चतुर्विध षड्विधा। तर्हि समुचित उत्तरं भवति चतुर्विधा इति। अत्र समुचित उत्तरं भवति चतुर्विधा। अस्ति परोक्षपद्धतिः कुत्र प्रचलति? वयं द्रष्टुम् अर्हामः पद्धतिषु कियत् अङ्कः आगच्छति। आरोहपद्धतितः अङ्कद्वयं, प्रत्यक्षपद्धतितः अङ्कद्वयम्, इदानीं पुनः परोक्षपद्धतितः अपि अङ्कद्वयं। परोक्षपद्धतिः कुत्र प्रचलति? गद्यशिक्षणे, वाक्यशिक्षणे, पद्यशिक्षणे, अन्वयशिक्षणे। स्पष्टं कर्तुम् इच्छामि अहम्। अत्र अन्वयः एव भवति किं? पद्यशिक्षणस्य एकः अंशः अस्ति। अत्र कन्फ्यूस् निमित्तम् अत्र विकल्पद्वयम् अस्ति, किन्तु अन्वये किमस्ति? पद्यशिक्षणस्य एकं सोपानम् अस्ति। पुनश्च किमस्ति? गद्यशिक्षणे प्रत्यक्षपद्धत्याः प्रयोगः प्रायतः भवति। वाक्यं किं भवति? व्याकरणशिक्षणे तत्र आरोह अवरोह पद्धत्याः प्रयोगं भवति। अतः समुचित उत्तरम् अत्र भवति पद्यशिक्षणे परोक्षपद्धत्याः व्यवहारं भवति। अग्रे वयं पश्यामः जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। अत्र उत्तरमेव अहम् उक्तवान्। एतत् सुभाषितम् अस्ति। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। समुचित उत्तरं सुभाषितमस्ति। जलबिन्दुनिपातेन क्रमशः पूर्यते घटः, सकर्म सर्वविद्यानां धनस्य च धर्मस्य च। सुभाषिततः साक्षात् प्रश्नः आसीत्। अग्रे प्रश्नः अस्ति, अग्रिमः प्रश्नः, किं चयनात्मक श्रवणस्य अन्तर्गतः भवति? प्रश्नः अस्ति चयनात्मकश्रवणस्य अन्तर्गतं किम् अस्ति? अत्र समुचित उत्तरं निमित्तं विकल्पाः चत्वारः सन्ति। नूतनशब्दस्य ग्रहणं, बहुवारं श्रवणं, शान्तचित्तश्रवणं, बाधाहीनश्रवणम्। अत्र सम्यक् उत्तरं भवति नूतनशब्दग्रहणं। नूतनशब्दग्रहणेन किं भवति? चयनात्मकश्रवणस्य वृद्धिः भवति। अग्रिमं प्रश्नमस्ति, किं भाषणकौशलस्य अंशः न भवति अथवा भाषणकौशलं न भवति? इदानीं यत् अस्माकं चत्वारि कौशलानि सन्ति तस्मात् भागात् एव प्रश्नः अस्ति। उच्चारणशिक्षणं किमस्ति? पठनकौशलस्य अन्तर्भुक्तं भवति। भाषणदक्षता भाषणकौशलस्य अन्तर्भुक्तं भवति। सम्भाषणदक्षता एषः अपि भाषणकौशलस्य एव अन्तर्भुक्तः अस्ति। अत्र पश्यन्तु भावग्रहणीयता। भावग्रहणं कुत्रापि न करोति सः। यत्किमपि कौशलम् अस्ति तत्र किं भवति? प्रत्येकेषु कौशलेषु किमपि तस्य वर्धनं भवति, किन्तु भावग्रहणीयता एतत् भिन्नं भवति। अतः अत्र समुचित उत्तरं भवति भावग्रहणीयता इति। अग्रिमं प्रश्नमस्ति, अनौपचारिकश्रवणं किम्? अनौपचारिक वयं सर्वे जानीमः शिक्षणं त्रिविधम् अस्ति। प्रायः औपचारिकम्, अनौपचारिकं, निरौपचारिकम् इति प्रायः त्रयः विधयः सन्ति अत्र। तथैव अनौपचारिकं श्रवणम् इत्युक्ते किम्? विकल्पचत्वारः सन्ति। विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धि, एकाग्रचित्तं, शब्दप्रदूषणं विना श्रवणं, पर्याप्तश्रवणम् इति चत्वारः विकल्पाः सन्ति। अत्र वयं सामान्यरूपेण ज्ञातुमपि पारयामः विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धि। अनौपचारिक अर्थात् यत् वयम् इच्छामः तदेव पठामः। यथा मम कृते पञ्चतन्त्रग्रन्थः रोचते, मह्यं पञ्चतन्त्रग्रन्थः रोचते, अतः अहं किं करोमि? पञ्चतन्त्रं मम विषयः नास्ति तथापि अहं पठामि। एवं किमस्ति? अनौपचारिकं श्रवणस्य अन्तर्भुक्तं भवति विषय अतिरिक्तं परन्तु पाठ्यसम्बन्धि इति। अग्रिमः प्रश्नः अस्ति, पद्यशिक्षादानस्य विशिष्टम् उद्देश्यं किम् अस्ति? पद्यशिक्षणसम्बन्धी अपि अहम् एकं पूर्वं वीडियों कृतवान्। ये न दृष्टवन्तः उपरि ऐ बटन् मध्ये अस्ति, गत्वा द्रष्टुम् अर्हन्ति। श्लोकावृत्ति, रस आस्वादनं, बोधशक्तेः उत्पादनं, समीक्षात्मकभावस्य उन्मेषः। ये सम्यक् उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये उत्तरं लेखितुम् अर्हन्ति। अत्र समुचित उत्तरं भवति रस आस्वादनम् इति अत्र सम्यक् उत्तरं भवति एव। अग्रे वयं पश्यामः गद्यशिक्षादानस्य सामान्यम् उद्देश्यं किम्? गद्यशिक्षादानस्य सामान्य उद्देश्यनिमित्तम् अत्र चत्वारः विकल्पाः सन्ति। साहस उत्पादनं, कथोपकथनं, शब्दानुशीलनम्, उच्चपठनं।
गद्यशिक्षणसम्बन्धी यदा अहं वीडियों कृतवान् तत्रापि अहम् उक्तवान् अत्र मुख्यलक्ष्यमस्ति भाषाशिक्षणम् इति। भाषाशिक्षणं भाषा अभ्यासः भवति। अतः समुचित उत्तरम् अपि अत्र भवति शब्दानुशीलनम् इति। अग्रिमः प्रश्नः, पृथिव्यां भाषाणाम् आद्य वाङ्मयः प्रकाशः कः? अत्यन्तं सरलः प्रश्नः अत्र एतद् वर्तते। इतोपि सरलः प्रश्नः वयम् अन्य कुतःचित् अपि प्राप्तुं न अर्हामः। आरण्यकं, रामायण, उपनिषद्, वेदः, चत्वारः विकल्पाः सन्ति। वयं सर्वे अपि उत्तरं जानीमः। समुचित उत्तरं भवति वेदः इति। वेदः अनन्तरं ब्राह्मणः, आरण्यकः, उपनिषदः, अनन्तरं रामायणम् आगच्छति। अतः समुचित उत्तरः वेदः इति। अग्रे अस्ति, कः वाक्यपद्यकारः? अर्थात् कः वाक्यपद्यग्रन्थं रचितवान्? एतदपि बहु सरलम् उत्तरं प्रश्नः अस्ति, बहु सरलः प्रश्नः अस्ति। यथा पाणिनि अष्टाध्यायीव्याकरणस्य रचनां करोति, पतञ्जलि किं करोति वयं सर्वे जानीमः, कात्यायनः, भर्तृहरिः अत्र भवति वाक्यपद्यकारः। अर्थात् भर्तृहरिः एव वाक्यपद्यं रचनां करोति, पतञ्जलि महाभाष्य रचनां करोति। अतः अत्र समुचित उत्तरं भवति भर्तृहरिः इति। भर्तृहरिः वाक्यपद्यकारः इति। तथैव अग्रे वयं पश्यामः, त्रिभाषासूत्रं कस्मिन् वर्षे प्रणीतं? त्रिभाषासूत्रं 19 अत्र विकल्पाः सन्ति 1954, 1956, 1955, 1957 चत्वारः विकल्पाः सन्ति। ये समुचित उत्तरं जानन्ति ते तत्र कामेण्ट् बाक्स् मध्ये अपि उत्तरं लेखितुम् अर्हन्ति। त्रिभाषासूत्रं मुदालियर आयोग वा माध्यमिक शिक्षा परिषद, माध्यमिक शिक्षा आयोग एव किं त्रिभाषासूत्रविषये एव आदेशं ददाति। स्वस्य प्रतिवेदने वदति त्रिभाषासूत्रं शिक्षादाने प्रवेशं कर्तुं माध्यमिकशिक्षापरिषद् अथवा तस्य अपरं नाम अस्ति मुदालियर आयोग इति। सः कदा करोति? 1956 तमे वर्षे एव स्वस्य प्रतिवेदनं शिक्षामन्त्रालयं ददाति। तत्र सः वदति त्रिभाषासूत्रं शिक्षादानविभागे प्रयोगं कर्तुं। चाणक्यादि प्रणीतं किं शास्त्रं सामाजिकमूल्यबोधं जागरणं करोति? चाणक्यं वयं सर्वे जानीमः। तस्य ग्रन्थाः सन्ति, नीतिश्लोकाः सन्ति, अर्थशास्त्रमस्ति, बहवः ग्रन्थाः सन्ति। तस्मिन् विषये अत्र अहं चर्चां न करोमि। गीतिशास्त्रं, नीतिशास्त्रं, रीतिशास्त्रं, भक्तिशास्त्रम्। अत्र समुचित उत्तरं किं भवति? वयं सर्वे अपि जानीमः, बहु अत्यन्तः सरलः प्रश्नः अस्ति, नीतिशास्त्रम् इति भवति। अग्रे अस्ति, मार्क्स् मुल्लर् 1857 मीते ख्रीष्टाब्दे कस्य प्रकाशनं कृतं? ऋग्वेदस्य प्रथमः ग्रन्थः अस्ति। ऋग्वेदस्य एव तत्र प्रकाशनं करोति मार्क्स् मुल्लर्। बहुवारमपि परीक्षासु, चयनपरीक्षासु अपि एषः प्रश्नः आगच्छति। श्लोकस्य अन्वयः किं भवति इति प्रश्नः अत्र अस्ति। अर्थमस्ति, कवितायाः अर्थप्रकाशः, गद्यरूपेण प्रकाशः, पदानां सन्धिविच्छेदः, समस्तपदविभक्तीनां निरूपणम्। कवितायाः अर्थप्रकाशः अन्वयद्वारा न भवति, तत्र भावार्थकथनं भवति। गद्यरूपेण प्रकाशः अत्र समुचित उत्तरं भवति। अन्वयं नाम गद्यम् इति। पद्यस्य अन्वय अर्थात् गद्यम् इति अपि वयं वक्तुम् अर्हामः। कदाचित् परीक्षासु प्रश्नः अपि आगच्छति, अन्वय नाम किम्, अर्थात् पद्यस्य गद्यरूपं किम् इति अपि प्रश्नः भवितुम् अर्हति। पद्यस्य गद्यरूपं भवति अन्वयः इति। पदानां सन्धिविच्छेदः अपि अशुद्धमस्ति। पुनश्च अस्ति समस्तपदविभक्तीनां निरूपणम् इति। अतः सम्यक् उत्तरं भवति गद्यरूपेण प्रकाशः इति। अग्रिमं प्रश्नमस्ति, सूत्रं किं? सूत्रम् इत्युक्ते किं? सूत्रम् इत्युक्ते विक्षिप्तस्य संक्षेपः। सूत्रम् अर्थात् एकं विशालकाय नाम परिभाषा भवति। यथा इको यणोचि इति एकं सूत्रमस्ति, तस्य यदा वयं व्याख्यां कुर्मः बहु दीर्घं भवति। इक् वर्णा के तत्र इक् वर्णानां यदि इक् वर्ण अन्ते अस्ति, पुनश्च अनन्तरं यदि अन्य स्वरवर्णः अस्ति, उभयोः मेलनेन किं भवति, एतद् विशालकाय व्याख्या अस्ति। अर्थात् विक्षिप्तस्य भिन्नभिन्नरूपेण ये सन्ति तेषां संक्षेपरूपं भवति सूत्रम्। अग्रे अस्ति अग्रिमः प्रश्नः, कविताशिक्षादानकाले खण्डान्वयपद्धतेः आदौ किं कार्यं?
खण्डान्वयपद्धतिविषये अपि अहम् एकं वीडियों कृतवान् अन्वयपद्धतिपाठनकाले, तदपि भवन्तः द्रष्टुम् अर्हन्ति। खण्डान्वयपद्धतेः किं किं भवति तदेकवारम् अहं श्रावयामि। अत्र प्रारम्भिकसमये वाक्यस्य प्रधानवाक्यं ते पश्यन्ति, अनन्तरं कर्तृपदं, पुनश्च तदनुगुणम् एकस्य प्रश्नानां निर्माणं कुर्वन्ति। दण्डान्वये केवलम् अर्थं वदन्ति, किन्तु खण्डान्वये प्रश्नोत्तरविधिः चलति। अत्र किं भवति, प्रारम्भिकसमये कर्तृपदस्य निरूपणं भवति, अनन्तरं क्रिया एकस्य किं पदस्य उत्तरनिमित्तं प्रश्नाः भवन्ति। एषा एव पद्धतिः वर्तते खण्डान्वयपद्धतिः। अग्रे अस्ति सन्धिपाठनकाले कस्मिन् विषये विशेषतः ध्यातव्यं। यदा वयं सन्धि पाठयामः, सन्धि व्याकरणस्य अन्तर्भुक्तः अस्ति। यदा वयं व्याकरणं पाठयामः तदा अस्माकं मुख्यं लक्ष्यं किम् अस्ति, प्रारम्भिके स्वरव्यञ्जन इत्यस्य ज्ञानं। तथैव यदा वयं सन्धिं पाठयामः तत्र अस्माकं मुख्यं किं भवेत्, स्वरविज्ञानविषये स्वरवर्णानां ज्ञानं, यथा स्वरवर्णानां ज्ञानं यथा तेषां भविष्यत् तस्मिन् विषये अस्माकं ध्यानं दातव्यम्। अग्रिमः प्रश्नः अस्ति, ह्यूरिस्टिक् प्रणाली भवति। ह्यूरिस्टिक् प्रणाली भवति प्राक्सैद्धान्तिकज्ञान अवगमनम् इति। सम्यक् उत्तरम् एतस्य भवति, प्राक्सैद्धान्तिकज्ञान अवगमनमेव ह्यूरिस्टिक् प्रणाली वर्तते। अग्रिमः प्रश्नः अस्ति, बहु सरलं प्रश्नम्। एतस्मात् सरलं प्रश्नम् अहं न दृष्टवान् अस्मिन् पर्याये। कस्य प्रतिष्ठे द्वे संस्कृतं संस्कृति तथा। अर्थात् प्रत्येकसंस्कृतछात्रः विद्यार्थी एतस्य उत्तरं जानाति इति अहं जानामि, अतः अस्य उत्तरम् अहम् अत्र वक्तुमेव न इच्छामि। भवन्तः सर्वे जानन्ति, अतः अहम् अत्र उत्तरं न उक्त्वा एव अग्रे गच्छामि। ये न जानन्ति ते कामेण्ट् बाक्स् मध्ये न लिखन्तु, अस्माकं टेलिग्राम् समये प्रवेशं कुर्वन्तु, एतस्य उत्तरम् अहं तत्र एव वदिष्यामि। अग्रिमः प्रश्नः अस्ति, संस्कृतस्य नामन् शब्दः जर्मनी भाषायां किम्। पुनरेकवारं पठामि। संस्कृतस्य नामन्, यत् नामन् इति शब्दः अस्ति, नाम इति आगच्छति, तस्य जर्मनी भाषया तस्य रूपं किं भवति इति। एतादृशप्रश्नः अपि 18+200 वर्षात् अर्थात् 2018 तमे वर्षे अपि आसीत्। एतस्य आङ्ग्लभाषया नामन् शब्दः आङ्ग्लभाषया किम् इति 16तमे वर्षे अर्थात् 2016 तमे वर्षे प्रश्नः आसीत्, नामन् इति शब्दस्य अर्थं किम् इति। अत्र समुचित उत्तरं भवति ऑप्शन ए, नेमिन् इति। नेमिन् इति किं भवति, नामन् शब्दस्य जर्मनी भाषायाम् अनुवादं भवति। अग्रिमः प्रश्नः अस्ति, परीक्षणं द्विविधम्। एकमस्ति मौखिकम्, अपरम् एकं किं। कथितं, वर्णितं, लिखितं, भाषितं। परीक्षणं सामान्यरूपेण अवगच्छामः। परीक्षणम् अर्थात् परीक्षा, मूल्याङ्कनं। छात्राणां मूल्याङ्कनं वयं कथं कुर्मः। एकं तु ते मौखिकरूपेण वदन्ति यत् तदेव एका मूल्याङ्कनपद्धतिः अथवा परीक्षणं भवति। अन्यमेकमस्ति लिखितरूपेण, ते यथा लिखित्वा प्रेषयन्ति तद् अन्यमेकं सोपानम् अस्ति। अतः परीक्षणं द्विविधम्, एकमस्ति मौखिकम्, अपरमेकं लिखितं। वर्णितम् अपि लिखितस्य एव अन्तर्भुक्तः, कथितं मौखिकस्य अन्तर्भुक्तः, भाषितमपि मौखिकस्य अन्तर्भुक्तः, किन्तु लिखितं स्वतन्त्रम् अस्ति एव। अस्तु, अग्रे गच्छामः अन्यं प्रश्नं प्रति। कस्मिन् वर्षे ओडिशासर्वकारेण प्राथमिकशिक्षकाणां कृते संस्कृते प्रशिक्षणं पुनः आरब्धम्। ओडिशासर्वकारस्य परीक्षा अस्ति, अतः ओडिशासर्वकारस्य एव योजना अस्ति। कस्मिन् वर्षे ओडिशासर्वकारः प्राथमिकशिक्षकाणां कृते संस्कृते प्रशिक्षणं पुनः आरम्भं करोति। 2010, 2013, 2011, 2012 चत्वारः विकल्पाः सन्ति अत्र। अत्र स्पष्टं कर्तुम् अहम् इच्छामि, किं भवति, माध्यमिकशिक्षा आयोगस्य नाम प्रतिवेदन अनुगुणम् उत्कले किं भवति, संस्कृतशिक्षा 8मी, 9मी, 10मी कक्षायां प्रायः मुख्यरूपेण एव आसीत्। तत्र 10मी कक्षायाम् एव किम् आसीत्, बाध्यबाधकतारूपेण एव आसीत्। अतः 2013 तमे वर्षे एव सर्वकारः किं करोति, प्राथमिकशिक्षकाणां संस्कृते प्रशिक्षणं पुनः आरम्भं करोति। अग्रिमः अतः अत्र समुचित उत्तरं भवति 2013 इति। अग्रे गच्छामः। अन्तिमः प्रश्नः, लेखनप्रणालीद्वारा छात्राणां किं वर्धयति। सामान्यमर्थमस्ति,
लेखनकौशलद्वारा छात्राणां किं वर्धनं भवति? श्रवणशक्तिः, स्मरणशक्तिः, पठनशक्तिः, भाषणशक्तिः। अत्र श्रवणशक्तिः तु न भवति, यदा शृणोति तदा श्रवणशक्तेः विकासः भवति। स्मरणशक्तेः विकासः भवति, यतोहि सः स्मृत्वा स्मृतिपटले यत् किमपि अस्ति तद् स्मृत्वा एव लिखति, अतः तस्य स्मरणशक्तेः विकासः भवति। यदि पठति चेत् पठनशक्तेः विकासः, भाषणं करोति चेत् भाषणशक्तेः विकासः, किन्तु यदा लिखति छात्रः तदा तस्य स्मरणशक्तेः विकासः भवति। अतः अत्र समुचित उत्तरं वर्तते स्मरणशक्तेः विकासः इति। तर्हि एतदेव आसीत् अद्यतनविषयः। अस्मिन् पर्याये वयं 2016 तमवर्षस्य प्रश्नपत्रस्य विश्लेषणं पुनश्च अभ्यासमपि कृतवन्तः। उत्तरं सम्यक् किं पुनश्च किमर्थम् इति प्रश्नस्य उत्तरमपि वयं ज्ञातवन्तः। अग्रिमपर्याये पुनः वयं 2018 तमवर्षस्य 19 तमवर्षस्य अपि प्रश्नानाम् अभ्यासं कुर्मः। इतोपि परीक्षा उपयोगी प्रश्नानाम् अपि वयम् अभ्यासं कुर्मः। तावत्पर्यन्तम् अहं विरमामि। वदतु संस्कृतं, जयतु भारतं, वन्दे मातरम्। धन्यवादः।